रविशंकर काळे मम पाठशालायां आरसी नायक माध्यमिक विद्यालये पेढेवर्षु मम कथायाः नाम अस्ति श्रुतावती। महर्षेः भरद्वाजस्य तनया श्रुतावती परमसुन्दरी विद्यासम्पन्ना च आसीत्। तस्याः तपोनिष्ठा अप्रतिमा। देवेन्द्रं पतिरूपेण प्राप्तुं तस्याः तीव्रतरेच्छा आसीत्। तदर्थं ब्रह्मर्षेः वसिष्ठं मार्गदर्शनेन उग्रं तपः समारभत। तपसा प्रसन्नः शुक्रः तस्याः सत्त्वपरीक्षणार्थं वसिष्ठस्य रूपधारणं कृत्वा तत्र आगतः। वसिष्ठमहर्षिं दृष्ट्वा प्रनुष्टमनः श्रुतावती तस्य स्वागतं विधाय भक्त्या सत्कृतवती। महर्षिः तस्यैः पञ्च बदरीफलानि दत्त्वा तैः पाकं कृत्वा परिवेषयितुमादिशत्। आधिकाले नदीं गतवती वसिष्ठे श्रुतावती पाकं समारभत। बहुकालपर्यन्तं चुल्योपरि अग्निसम्पर्के स्थापितान्यपि बदरीफलानि न भगवतां कृतानि। श्रुतावत्याः काष्ठसङ्ग्रहः समाप्तिं गतः। वसिष्ठस्य आगमनवेला आसन्। अतिथिसत्कार्ये व्यत्ययं न तपस्विनी स्वपादौ काष्ठवत् स्थितासने संस्थाप्य औष्णं प्रवर्धयति। वसिष्ठरूपी सङ्ग्रन्थनेन आन्धिकं समाप्य आश्रमम् आयातम्। श्रुतावत्याः दैह्यमानं पादौ दृष्ट्वा मृदु हसन् ताम् उत्थाय उपगृह्णाति। श्रुतावत्याः आश्रमपरिसरं बदरीवचनतीर्थम् इति ख्यातम् इति महाभारते उल्लेखः दृश्यते। धन्यवादः।